शृगे गौरभ्यो नमः ॐ तत्सत् ॐ एकदन्तं महाकायं लंबोदरं गजाननं विघ्नविनाशकं देवं हेरंबं प्रणमाम्यहं अथ किलाकस्तव ॐ नमः चंडिकावै ओम अस्या श्री श्रीकीलस्तव मंत्र शीवर्षि सप्तशती श्रीजगदंबा जपे सप्तती पाठंगजपे विनियर्कंडे उवाच शुद्ध ज्ञान देहाय त्रिवेदी दिव्य चक्षुषे श्रेया प्राप्ति निमित्ताय नमः सोमार्ध धारिणे सर्वमेतद् बीजानियान् मन्त्रानां अपिकीलकम् शोपी क्षेमम बप्नोति सततं जप्यत परः सिद्धं तच्चाटनादीने कर्माणि एते न स्तुवतं देवीं स्तुत्रवृन्देन भक्तितः न मन्त्रो नौषधं तस्य न किञ्चिदपि विद्यते विनाजप्येन सिद्धेत्तु सर्वमुच्चाटनादिकम् समग्रान्यपि सेत्स्यन्ति लोकशङ्कमिमांहरः कृत्वा निमन्त्रयामास सर्वमेवमिदं शुभम् स्तोत्रं वै चण्डिकायास्तु तच्च गुह्यं चकारसः समाप्नोति सुपुण्येन तां यथा बन्निमन्त्रिणां सोऽपि क्षेममवाप्नोति सर्वमेव न संशयः कृष्णायां वा चतुर्दश्यामष्ट्यं यां समाहितः ददाति प्रतिगृह्णाति नान्यथ्यैषा प्रसीदति इत्थं रूपेण कीलेन महादेवेन कीलितं यो विधावैनां चण्डीं जपति नित्यशः ससिद्धसगनः जायते ध्रुवं न तस्य भयं कापि न जायते नापमृत्युवशं याति मृते च मोक्षमाप्नुयात् ज्ञात्वा प्रारभ्य कुर्वित यकुर्वानो विनश्यति ततो ज्ञात्वैव सम्पूर्णमिदं प्रारभ्यते बुधैः सौभाग्यादि च यत्किञ्चित् दृश्यते ललनाजने तत्सर्वं तत्प्रसादेन तेन जप्यमिदं शुभम् शानैस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्चकैः भवत्येव समग्रापि ततः प्रारभ्यमेव तत् ऐश्वर्यं तत्प्रसादेन सौभाग्यारोग्यमेव च शत्रुहानि परो मोक्षः स्तूयते सा न किञ्जनैः चण्डिकाङ्हृदयेनापि यस्मृत्सततं नरः हृद्यङ्काममवाप्नोति हृदि देवि सदा वसेत् अग्रतोऽमुं महादेव कृतं कीलकवारणं निष्किलञ्च तथा कृत्वा पठितव्यं समाहितैः